येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं। श्रौत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोक्तगुणो विभुर्विजयकेतराम्। उत्तरकृतन्तप्रकरणे अस्माकं विषयः चलति। इदानीं गतदिवसे वयं करणाधिकरणयोश्च इति सूत्रपर्यन्तं दृष्टवन्तः। करणाधिकरणयोश्च इति सूत्रं करणार्थे तत्र उपपदे करणे उपपदे अधिकरणकारके च तत्र किं भवति धातुमात्रात् धातोः ल्युट् प्रत्ययः भवति इति उक्तं। ल्युट् प्रत्ययान्तशब्दानाम् अस्माकं परिचयः तु अस्ति एव। तत्र विशेषतया तत्र कृत्यल्युटो बहुलम् इत्यस्य आधारेण अन्येषु अर्थेषु यदा भावार्थे कर्मार्थे तु भवत्येव तद्विहाय कृत्यप्रत्ययानां ल्युट् प्रत्ययानां च ल्युट् प्रत्ययस्य च तत्र बहुलत्वम् अस्ति। इत्युक्ते तत्र किं भवति अन्येषु अर्थेषु अपि भवति इति। क्वचित् प्रवृत्ति क्वचित् अप्रवृत्ति क्वचित् विभाषा क्वचित् अन्यदेव। करणाधिकरणयोश्च इति करणार्थे तत्र उदाहरणमुक्तम् इद्म प्रव्रश्चनः कुठारः गोदोहनी स्थाली इति प्रथम उदाहरणं करणार्थकस्य उदाहरणं। द्वितीयं तु अधिकरणार्थस्य उदाहरणमस्ति। अनन्तरम् उक्तम् एतस्य सूत्रस्य अनुवृत्ति कियत्पर्यन्तं भवति अधिकारः भवति कियत्पर्यन्तं कलह प्राक्। कलह प्राक् इत्युक्ते तदपि मया उक्तम् ईषदुस्सुषु कृच्छ्राकृच्छ्रार्थेषु कृच्छ्राकृच्छ्रार्थेषु खल् इति सूत्रं 33126 इदं 117 अस्ति। 126 पर्यन्तम् एतस्य सूत्रस्य अधिकारः अस्ति इति एतावत् पर्यन्तं वयं गतदिवसे चर्चितवन्तः। तदनन्तरं वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति अत्र अन्तरदेशे इति अग्रिमं सूत्रम्। अन्तरदेशे इति सूत्रमस्ति। अन्तरदेशे इत्यस्य सूत्रस्य एवं अर्थः अस्ति। तत्र एकं तु द्विपदं सूत्रमस्ति। अन्तरदेशे इत्यस्य अन्तः अन्तर् अदेशे इति अस्ति। अन्तर् अदेशे इति द्विपदं सूत्रमस्ति। एतत् अन्तर् इति एकं पदं, द्वितीयं पदमस्ति अन्तर् इति पञ्चम्यर्थम् अव्ययमस्ति। न देशः आदेशः तस्मिन् इति आदेशे इति तस्य विग्रहवाक्यं। न देशः आदेशः तस्मिन् इति आदेशे इति तस्य विग्रहवाक्यं। नैतत्पुरुषः तत्र समासः सप्तम्यन्तं पदम् इति अन्तर् आदेशे इति तत्र द्विपदं सूत्रमस्ति। तस्य विवरणं पश्यामः। एतत् किञ्चित् आनुषङ्गिकं सूत्रम् अष्टमाध्यायस्य सूत्रमस्ति। पश्यतु अत्र अन्तर् इत्यस्मात् उत्तरस्य हन् धातोः नकारस्य तदैव णत्वं भवति यदा नकारात् पूर्वं ह्रस्वः अकारः विद्यते इति अस्ति। अन्तर् अन्तर् इत्यस्मात् उत्तरस्य हन् धातोः नकारस्य तदैव णत्वं भवति यदा नकारात् पूर्वं ह्रस्वः अकारः विद्यते चेत् इति उक्तम्। तत्र कश्चन नियमः उक्तः, परन्तु तत्र एवमपि अस्ति अयं शब्दः देशवाचकः न स्यात्। आदेशे इति उक्तम्। आदेशे इति उक्तं, परन्तु निर्मितेन शब्देन
देशस्य निर्देशः कर्तव्यः अस्ति चेत् नत्वं न विधीयते इत्यपि उक्तम्। अर्थात् अयं विषयः देशवाचकशब्देन सह न युज्यते। यदि देशवाचकशब्दः भवति एवं तर्हि तत्र नत्वं न भवति। तत्र अन्तःशब्दात् हन्तेः नस्य नत्वं स्यात् इति अस्ति। तत्र एवम् अस्ति, हन्तेः अत्पूर्वस्य अनन्तरम् अत्र पश्यतु, रसाभ्यां नोणः समानपदे इति तत्र अनुवर्तते। अनन्तरं तर्हि एवमस्ति, अत्र अनुवृत्तिमध्ये पूर्णं न दत्तं, न दृश्यते। वस्तुतः हन्तेरत्पूर्वस्य अनन्तरम् अट्कुप्पाङ्गणं व्यवायेपि अनन्तरं रसाभ्यां नोणः समानपदे, एतत् सर्वम्, एतस्य सर्वस्यापि तत्र अपेक्षा अस्ति एतेषां सर्वेषां सूत्राणां। हन्तेरत्पूर्वस्य अट्कुप्पाङ्गणं व्यवायेपि अनन्तरं रसाभ्यां नोणस् इति सर्वं किञ्चित् किञ्चित् तत्र ईषन्मात्रं तत्र प्रवर्तते एव। तर्हि तत्र एवमस्ति, देशवाचकशब्दः देशवाचकार्थः नास्ति चेत्, देशवाचकः अर्थः नास्ति चेत् तर्हि तत्र अन्तर्शब्दात् रेफस्य परे हनु धातोः ह्रस्वाकारपूर्वकनकारस्य नत्वं भवति इति अस्ति। ह्रस्व अकारपूर्वक नकारस्य एव भवति, कारणं सर्वत्र तद् भवितव्यम् इति नास्ति। कुत्रचित् अकारस्य लोपः भवति, घ्नन्ति इत्यादि उदाहरणानि भवन्ति, तत्र तु अयं विषयः न भवति इति तदेव तत्र अत्पूर्वस्य इति उक्तम्। अर्थात् किं किम् अस्ति, अनुधातोः योगे अन्तर्शब्देन सह योगे तत्र नकारस्य नत्वं भवति इति अस्ति। अन्तर्हननम् इति तत्र शब्दः। अन्तर्हननम् इति एकः शब्दः। अन्तर्हननम्, अन्तः हन्यते अनेन, अन्तः एव हन्यते अनेन इति अर्थे अन्तर्हननम् इति एकः शब्दः। अन्तर्हननम् इति शब्दे तस्य विग्रहवाक्यमस्ति, अन्तः हन्यते, करणार्थे अस्ति, करणार्थस्य अधिकारः। अन्तः हन्यते अनेन इति विग्रहवाक्यम्। अन्तः हन्यते अनेन इति तस्य विग्रहवाक्यमस्ति। तर्हि एवम् अन्तः हन्यते अनेन इत्यर्थे अन्तर्शब्दात् हनु धातुः भवति। अन्तर्शब्दात् तत्र हनु धातुः भवति। अन्तरे इति भवति, तस्मात् हनु धातुः। अन्तर् इति अस्ति, हनु धातुः अस्ति, अन्तर् हन् इति भवति। तस्मात् ल्युट् प्रत्ययः, अन्तर्हन्यते इति तत्र कर्णाधिकरणयोश्च इति सूत्रेण ल्युट् प्रत्ययः भवति चेत् यु भवति। ल्युट् इत्यत्र यु अवशिष्यते। अन्तर् हन् अन् इति भवति, यु इत्यस्य अन आदेशः। तर्हि अन्तर्हनन इति भवति। अन्तर्हनन इति मिलित्वा किं भवति, अत्र पश्यतु, अत्र किं भवति इत्युक्तम्, अत्र हन् अन्तर् इति पूर्वमस्ति, हन् धातुः अस्ति, नकारात् पूर्वम् अकारः अस्ति, ह इति हकारोत्तर अकारः अस्ति। तर्हि अत्र नकारस्य स्थाने नकारादेशः भवति। तर्हि किं भवति, अन्तर् ह न नम् इति भवति। एवं भवति, अन्तर्हननं हनन इति भवति। पश्यतु, अन्तर्हनन इति भवति। तस्मात् सुप्रत्ययः भवति। सुप्रत्ययस्य किं भवति, नपुंसकलिङ्गे अम् इति आदेशः भवति। सुप्रत्ययस्य स्थाने अमादेशः। अमादेशे पूर्वरूपे अन्तर्हननम् इति शब्दः भवति। अन्तर्हननम्
इति शब्दः भवति। एवम् अन्तर्हननम् इति शब्दः। अन्तर् हन् इत्यस्मात् एवं भवति प्रक्रिया। अन्तर् हन् इति भवति। एवं एवं तस्य तस्य सूत्रस्य विवरणम् एवं दत्तमस्ति। पश्यतु, अन्तःशब्दात् हन्तेः नस्य नः स्यात् अन्तर्हननं देशे तु अन्तर्हननः देशः इति अस्ति। तत्र नकारस्य नत्वं न भवति। यदि देशवाचकशब्दः भवति, देशाभिधानं भवति, देशस्य अभिधानं भवति, अर्थात् अयं शब्द अनेन शब्देन, तर्हि तत्र तत्र किं न भवति, तत्र नकारस्य नत्वं न भवति। अन्तर्हननः देशः, तत्र अन्तर्हननः इत्येव भवति, नकारस्य नत्वं न भवति। अत्पूर्वस्य इत्येव इति उक्तम्। अकारपूर्वस्यैव भवति, नकारात् पूर्वम् अकारः अस्ति चेदेव भवति, अन्यथा न भवति। तस्य प्रत्युदाहरणं पश्यतु, अन्तर्घ्नन्ति इति प्रत्युदाहरणमस्ति। अन्तर्घ्नन्ति, अन्तर्घ्नन्ति हनु धातु अस्ति, हनु धातु अस्ति, परन्तु तत्र घ्नन्ति इत्यत्र नकारात् पूर्वम् अकारः नास्ति। तत्र घ्नन्ति इत्यत्र केवलं तत्र किं भवति, घ्नन्ति इत्यत्र स्वरः एव नास्ति। घ्नन्ति इत्यत्र किं भवति, पश्यतु, अत्र घ्नन्ति इत्यत्र नकारात् पूर्वं तत्र विश्लेषणं कुर्मः वयं, तर्हि किमस्ति, घ अस्ति, घ इति हलन्त घ, तत्र स्वरः एव नास्ति, घ अस्ति, न अस्ति, ति अस्ति, एवमस्ति घ्नन्ति। तर्हि अत्र पश्यतु, नकारात् पूर्वम् अकारः नास्ति, नकारात् पूर्वम् अकारः नास्ति इति कृत्वा अत्र नत्वं न भवति। तद् दर्शयितुमेव सूत्रे तत्र हन्तेरत्पूर्वस्य इति अत्पूर्वस्य इति प्रतिपादितम्। अत्पूर्वस्य इति प्रतिपादनस्य लाभः प्रयोजनम् एतादृशसन्दर्भेषु नत्वं न भवति। यदि नकारात् पूर्वं यदि स्वरः नास्ति, अकारः नास्ति, ह्रस्वः, तत्र न भवति, तत्र न भवतु इति कृत्वा सूत्रे तत्र कस्य शब्दस्य प्रयोगः कृतः, अत्पूर्वस्य इति प्रयोगः कृतः, अत्पूर्वस्य इति प्रयोगः कृतः। तद् सः एकः विषयः। तदनन्तरं पुनः अग्रे वयं गच्छामः। तर्हि अन्तर्घ्नन्ति इति प्रत्युदाहरणं तत्र दर्शितं। तदनन्तरम् अग्रे किम् उदाहरणम्, अग्रे इतोपि एकं, तपरः किम् इति प्रश्नः। तपरः किम् इति प्रश्नः तत्र एवमस्ति, अत्पूर्वस्य इत्यत्र तपरकरणं किमर्थं कृतम् इति अस्ति। तदेव तपरः किं, ह्रस्व अकारस्य इति किमर्थं, ह्रस्व अकारस्य इति किमर्थं दत्तम् इति प्रश्नः। तर्हि अत्र दीर्घः आकारः भवति, तत्र न भवति। तत्र एवमस्ति, अन्तर्हानि, तदनन्तरं तत्र एतद् भूत्वा अन्तरघानि इति शब्दः अस्ति। अन्तरघानि इति, अन्तरघानि इत्यत्र अन्तरशब्दः, अन्तरशब्दात् परं हन् धातुः, नकारः अस्ति, तस्य आकारः पूर्वमस्ति। अत्र पश्यतु, अन्तरघानि इति अस्ति, हानि, तर्हि तत्र दीर्घः अकारः अस्ति। अत्र ह्रस्वः अकारः यत्र भवति तत्रैव अयं नियमः भवति, अन्यत्र न भवति इति दर्शयितुं तत्र सूत्रे तपरत्वं कृतं। केवलं नकारात् पूर्वं ह्रस्वः अकारः भवति चेदेव नकारस्य नत्वं भवति, अन्यथा न भवति। दीर्घाकारः भवति चेत् न भवति। यदा अन्तरकारी इत्यत्र नकारात् पूर्वं दीर्घः अकारः अस्ति, तस्मात् तत्रापि एतत् न भवति इति अस्ति। एतावदेव तस्य विवरणम् अस्ति। तत्र पश्यतु, एतदेव तत्र यत्र अधिकविवरणं नास्ति। अत्र अहं पश्यामि, बालमनोरमायामपि अधिकं विवरणं तु नास्ति, तावदेव अस्ति। अस्तु, अग्रे गच्छामः। तर्हि अयनं च इति अग्रिमं सूत्रम्। एतदपि आनुषङ्गिकं सूत्रम्, अर्थात् अस्य प्रकरणस्य सूत्रं नास्ति। एतत् पश्यतु भवन्तः, अष्टमाध्यायस्य चतुर्थपादस्य 25तमं सूत्रम्, अयनं च इति सूत्रमस्ति।
पश्यतु द्विपदं सूत्रम् अयनं च इति पूर्व तत्र अयनस्य नो अन्तशब्दात् परस्य इति अत्र दत्तमस्ति। अत्रापि विषयः एवमेव अस्ति। पूर्वत्र सिद्धम् अनन्तरं संहितायाम् अधिकारः भवति। अनुवृत्तिः अस्ति अन्तर् इति अनुवर्तते, अदेशे इति अनुवर्तते, रसाभ्याम् इति अनुवर्तते। प्रकरणं भिन्नम् आनुषङ्गिकं सूत्रम् अष्टमाध्यायस्य चतुर्थपादस्य सूत्रं नत्वविधायकं सूत्रम्। तत्र अयनम् इति शब्दः अन्तर् इति शब्दात् परः विद्यमानस्य अयनशब्दस्य नकारस्य नकारादेशः विधीयते। पश्यतु इदं सूत्रार्थः एवमस्ति। तत्रापि एवमेव अस्ति। अदेशे इति अस्ति। तस्य देशवाचक देशाभिधायकत्वं न भवेत्, देशाभिधानं न भवेत् इति नियमः। पूर्वसूत्रे यः नियमः उक्तः देशाभिधानम् इति पूर्वसूत्रे यः नियमः उक्तः तदत्रापि भवति। अदेशे इति अन्तर्शब्दात् परः विद्यमानस्य अयनशब्दस्य नकारस्य णकारादेशः विधीयते। अन्तर् इति इत्यस्मात् परस्य अयनशब्दस्य तदेव सिद्धान्तकौमुद्यां पश्यामः वयम्। अत्र प्रक्रियापि दत्तमस्ति। पश्यतु अन्तः अयनम्, अन्तः अयनम्, अन्तरयनम् इति अस्ति। अन्तर् तत्र उभयदापि एवं भवति। तत्र अयगतौ इति धातोः अपि अन्तरयणम् इति शब्दः व्युत्पद्यते। अनन्तरं इणगतौ इति धातोः अपि अन्तरयनम् इति शब्दः निष्पद्यते। तत्र एवमस्ति। अन्तः अन्तः इति कर्णाधिकरणयोश्च अन्तर् ल्युट् प्रत्ययः भवति, अनादेशः भवति, अयनशब्दः भवति। अन्तर् इति अस्ति, समासः अपि भवति। तत्र एवमस्ति। अन्तर् अयन इति भवति। अन्तरयन अन्तर् इति एकमस्ति। एतत् विशेषतया किमपि नास्ति। अन्तर् प्लस् अयन, अयन इति शब्दः अय धातु, अन्तर् प्लस् अय, अय धातु, अय धातु अस्ति। अन्तर् अय, अय धातु, अय धातु तत्र भवति। अयगतौ इति धातु अस्ति। अयति वयं जानीमः, अयनं रामायणम् इत्यादि। अय धातु, अय धातोः ल्युट् प्रत्ययः भवति, तस्य अन आदेशः भवति। एवं तिष्ठति, एवं तस्य स्थितिः अस्ति। तर्हि पश्यतु, एतत् मिलित्वा किं भवति? अन्तरयन इति भवति। अन्तरयन इति भवति, इति प्रातिपदिकं भवति। अन्तरयन इति प्रातिपदिकं भवति। तत्र अयनं च इति सूत्रेण तत्र किं भवति? अन्तरयण इति भवति, णत्वं भवति। अन्तरयण, तस्मात् सुप्रत्यये तस्य पुनः अमादेशे अन्तरयणम् इति रूपं भवति। अन्तरयणम् इति भवति। एवं भवति पदम्, एवं पदं भवति। अन्तरयणम् इति भवति। तर्हि अन्तरयण इति तद् उदाहरणं तत्र उक्तम्। अन्यथा देशवाचकार्थः भवति, देशाभिधानं भवति, तत्र तु अन्तरयनः इति भवति। तत्र णत्वं न भवति। अन्तरयनः देशः इति तत्र णत्वं न भवति। अन्तरयनः इति भेदः। अत्र अन्तरयणम् इति, अनन्तरम् अत्र अन्तरयनः इति एवं शब्दद्वयं तत्र व्युत्पद्यते इति उक्तं तत्र। इति एतावत् तस्य विवरणमस्ति। तदनन्तरं वयम् अग्रे गच्छामः। एतावदुक्त्वा इदानीम् अग्रिमं सूत्रमस्ति पुंसि संज्ञायां घः प्रायेण इति सूत्रमस्ति। इदानीं प्रकरणम् अनुसरामः। उत्तरकृदन्तप्रकरणस्य सूत्रमस्ति, तृतीय अध्यायस्य तृतीयपादस्य 118 तमं सूत्रमस्ति। पुंसि संज्ञायां घ प्रायेण
इति 18 एक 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 अष्टादशोत्तर 100 अस्ति तत्र सूत्रसङ्ख्या। वयं तत्र घ प्रत्ययविधायकम् इदानीं सूत्रं पश्यामः। पुंसि संज्ञायां खः प्रायेण इति चतुष्पदं सूत्रम्। पुल्लिंगे पुंसि सप्तमी एकवचनं, संज्ञायाम् इति सप्तमी एकवचनं, खः इति प्रथमा एकवचनं, प्रायेण इति तृतीया एकवचनं। करणाधिकरणयोः इति अनुवृत्तिः अस्ति, अत्र च इति अनुवृत्तिः अस्ति, कृत् इति। तत्र पुल्लिङ्गयोः करणाधिकरणयोः अभिधेययोः धातोः खा प्रत्ययः भवति समुदायेन चेत् संज्ञा गम्यते इति। कस्यचित् संज्ञार्थे यदि कस्यचित् संज्ञा विशेष संज्ञा इति यत्र भवति तादृश अर्थे गम्यमाने इति अस्ति। संज्ञायाम् इति उक्तं। पुल्लिङ्गे संज्ञा यत्र वाच्यं भवति, संज्ञा इति कस्यचित् एव नामरूपं, तत्र पुल्लिङ्गे संज्ञावाच्ये करणार्थे अधिकरणार्थे च प्रायः किं भवति, प्रायेण ख प्रत्ययः भवति इति उक्तं। प्रायेण घ प्रत्ययः भवति, वैकल्पिकम् अस्ति यया दृष्ट्या। प्रायेण घ प्रत्ययः भवति इति उक्तं। तर्हि घ प्रत्यय विधायकं सूत्रमस्ति एतत्। करणाधिकरणार्थे, करणार्थे अधिकरणार्थे पुल्लिङ्गे भवति अयं शब्दः। अस्य शब्दस्य वैशिष्ट्यं तत् पुल्लिङ्गे भवति। यदि आकरः इत्यादि शब्दाः भवन्ति, आकरः, आलयः इत्यादि शब्दाः भवन्ति तत्र, तदग्रे वयं पश्यामः। तर्हि सूत्रार्थः स्पष्टः। किमस्ति, पुंसि संज्ञायां पुल्लिङ्गयोः करणाधिकरणयोः अभिधेययोः धातोः ख प्रत्ययः भवति समुदायेन चेत् संज्ञा गम्यते, संज्ञार्थे गम्यमाने इति उक्तमस्ति। तत्र एतदेव तत्र पश्यतु, पुंसि करणाधिकरणयोरित्येव इति। तत्र अधिकविवरणं बालमनोरमायां नास्ति, सिद्धान्तकौमुद्यामपि नास्ति, केवलं पूर्वसूत्रस्य अपवादसूत्रः अपवादसूत्रमस्ति इति उक्तं। कारण ल्युट् प्रत्ययविधायकं सूत्रं पूर्वम् आगतमासीत्, तस्य अपवादः एषः। करणाधिकरणयोश्च इत्यस्य अपवादः इति अस्ति तत्र। तदेव पूर्वसूत्रस्य, कारण पूर्वसूत्रं नाम करणाधिकरणयोश्च इति 117, अनन्तरम् अत्र 118। तर्हि पूर्वसूत्रापवादः इत्युक्ते ल्युटः अपवादः एषः। एतस्य उदाहरणं, तर्हि सूत्रार्थः स्पष्टः। सूत्रार्थः तु इतः काशिकातः वयं दृष्टवन्तः। एतदेव एतदस्ति सूत्रार्थः। पुल्लिङ्गयोः करणाधिकरणयोः, तत्र मुद्रणदोषः अस्ति, पुल्लिङ्गयोः करणाधिकरणयोः अभिधेययोः धातोः कः प्रत्ययः भवति समुदायेन चेत् संज्ञा गम्यते इति अस्ति। तत्र एवं तस्य विवरणम् अस्ति। तत्र वयं पश्यामः, एतत् सूत्रम् उक्त्वा आचार्यः अपरम् एकम् आनुषङ्गिकं सूत्रमपि तत्र दर्शितवान् अस्ति। तदनन्तरमेव तत्र एतस्य विवरणम् उदाहरणं तत्र दत्तमस्ति। तेन कारणेन अत्र उदाहरणं तु दत्तं नास्ति। एतस्य सूत्रस्य उदाहरणं मिलित्वा अग्रिमसूत्रोत्तरं तस्यापि उदाहरणं ददाति। तदर्थं वयम् अग्रिमं सूत्रमपि अस्माभिः इदानीं द्रष्टव्यमस्ति। छादेर्धे द्युपसर्गस्य अद्युपसर्गस्य इति अस्ति। तत्र एकम् आनुषङ्गिकं सूत्रं प्रकरणानुसारम् अत्र आगतं। षष्ठाध्यायस्य सूत्रमस्ति। अष्टाध्याय्यां छादेः घे अद्युपसर्गस्य इति पदच्छेदः। छादेर्घे द्व्युपसर्गस्य सूत्रस्य उच्चारणमेवमस्ति। छादेर्घे द्व्युपसर्गस्य, तत्र छादेः इति, अनन्तरं घे इति, अनन्तरम्
अद्युपसर्गस्य इति एवं त्रिपदं सूत्रमस्ति। त्रिपदं सूत्रमस्ति। द्वौ उपसर्गौ यस्य सः द्युपसर्गः इति अस्ति। तत्र विग्रहवाक्यं द्वौ उपसर्गौ द्युपसर्गौ द्युपसर्गः द्वौ उपसर्गौ यस्य सः इति बहुव्रीहि समासः। द्वौ उपसर्गौ यस्य सः इति द्युपसर्गः न द्युपसर्गः अद्युपसर्गः। अर्थात् द्वौ वा ततोपि अधिकं वा उपसर्गः यत्र नास्ति तादृशः इत्यर्थः। अद्युपसर्गस्य छादेः छाद धातु तस्य छाद धातोः अङ्गस्य उपधायाः ह्रस्वः भवति खप् प्रत्यये परे इति सूत्रार्थः। पश्यतु, छादेः छाद धातोः अङ्गस्य अद्युपसर्गस्य घप् प्रत्यये परतः उपधायाः ह्रस्वः भवति इति अस्ति सूत्रार्थः। यदा उरच्छतः प्रच्छतः दन्तच्छतः इत्यादि इत्यादि उदाहरणानि भवन्ति। छाद धातु तस्मात् तदपि अद्युपसर्गस्य तस्य पूर्वम् उपसर्गद्वयम् अथवा ततोपि अधिकं न स्यात्, एको उपसर्गः चलति। खप् प्रत्यये परे परतः उपधायाः ह्रस्वः भवति। उपधायाः ह्रस्वः भवति इति अस्ति। द्विप्रभृत्युपसर्गहीनस्य छादेः ह्रस्वः स्यात् घे परे इति सिद्धान्तकौमुदी। द्विप्रभृत्युपसर्गहीनस्य छादेः ह्रस्वः स्यात् घे परे इति अस्ति। दन्ताः छाद्यन्ते अनेन इति दन्तच्छतः इति उदाहरणं। दन्ताः छाद्यन्ते अनेन दन्तच्छतः इति। यदा अस्माकम् ओष्ठः दन्तच्छतः ओष्ठः इति अस्ति। दन्तच्छतः दन्ताः छाद्यन्ते अनेन इति अस्ति। तत्र दन्तच्छतः इति शब्दः भवति। तस्य एवं तत्र ह्रस्वविधायकं सूत्रम्, उपधायाः ह्रस्वविधायकं सूत्रमिदं। तत्र उदाहरणाय दन्तच्छतः इति तत्र दत्तमस्ति। पश्यामः वयं कथं तस्य प्रक्रिया भवति इति। तर्हि सूत्रार्थः स्पष्टः। छाद धातु तदपि द्वि उपसर्गरहितः स्यात्, तस्य पूर्वं द्वौ वा ततोपि अधिकौ वा उपसर्गाः न भवन्ति, तादृश छाद धातु। तस्मात् घप् प्रत्यये परे किं भवति? उपधायाः ह्रस्वः भवति इति अस्ति। छद अपवारणे इति धातुः अस्ति। छद अपवारणे इति एवमस्ति। छद धातु छद अपवारणे इति धातुः अस्ति। पश्यतु, छादयति छदति इति धातुः। तर्हि छद धातोः विषयः एषः। छद धातोः कथं भवति इति पश्यामः। तत्र किं भवति? छद धातोः निच् प्रत्ययः। छद धातोः निच् प्रत्ययः भवति। इति निच् प्रत्ययः भवति चेत् तत्र पुनः तत्र उपधा एतदपि भवति, वृद्धिः भवति। तर्हि तत्र किं भवति? छा इति भवति। एवं भवति। छादि इति भवति। छादि इति भवति। निचन्तमस्ति छादि इति। सनाद्यन्ताः धातवः इति तत्र धातुसंज्ञा भवति। पुंसि च संज्ञायां खप् प्रायेण इति सूत्रेण तत्र खप् प्रत्ययः भवति। खप् प्रत्ययः भवति चेत्
तत्र किं भवति छादि आ इति भवति छादि अ इति भवति खप्रत्ययः भवति चेत् छादि आ नेरनिटि इति सूत्रेण तत्र नि इत्यस्य लोपः भवति तर्हि छाद् छाद् इति भवति नेरनिटि इति छादि आ नेरनिटि इति तत्र नि इत्यस्य लोपः भवति छाद् तर्हि दन्त शब्दः पूर्वमस्ति दन्ताः छाद्यन्ते इति दन्तशब्दः तदनन्तरं छाद इति भवति दन्त अनन्तरं छा णि इत्यस्य लोपः भवति अकारः भवति तर्हि दन्तच्छाद इति भवति एतत् अस्ति दन्तच्छाद इति दन्तच्छाद इति स्थिते तत्र किं भवति दन्तच्छाद इति स्थिते तत्र तुक् आगमः भवति दन्तच्छाद इत्यस्य तत्र किं भवति तुक् आगमः भवति दन्तच्छाद इति तत्र छेच इति सूत्रेण अत्र तुक् आगमः भवति तुक् आगमः भवति तुक् आगमः भवति चेत् तुक् आगमस्य तत्र किं भवति तुक् आगमः भवति तस्य तकारस्य थोस्सुनाश्चुः इति स्तुत्वं भवति स्तुत्वं भवति चेत् तत्र किं भवति दन्त छाद इति भवति पश्यतु एवं भवति दन्त छाद इति भवति दन्तच्छाद इति भवति अत्र प्रत्ययः परे अस्ति घे परे इदानीं पश्यतु उपधायाः ह्रस्वः भवति अनेन सूत्रेण अत्र उपधा आकारः अस्ति छाद इति आकारः अस्ति एतस्य आकारस्य ह्रस्वः भवति चेत् तत्र किं भवति दन्तच्छद इति भवति दन्तच्छद इति तत्र भवति एवं रूपं सिद्ध्यति पश्यतु एतस्य एवं गच्छति दन्तच्छद इति भवति तस्मात् सुप्रत्ययस्य विसर्गे दन्तच्छदः इति तत्र रूपं भवति दन्तच्छदः इति तदेव सिद्धान्तकौमुद्याम् उदाहरणं दत्तं पश्यन्तु भवन्तः दिप्रवृत्तिप्रसर्गहीनस्य दन्ताः छाद्यन्ते अनेन इति दन्तच्छदः इति उदाहरणं तत्र दत्तमस्ति दन्तच्छदः इति शब्दः तत्र तद् एकम् उदाहरणमस्ति दन्तच्छदः इति तदनन्तरं पुनः अग्रिमम् एकम् उदाहरणमपि तत्र दत्तमस्ति प्रच्छदः प्रकर्षेण छाद्यन्ते अनेन इति प्रच्छदः इति उदाहरणमस्ति तद् एकम् अपरम् उदाहरणं प्रच्छदः तदपि वयं जानीमः प्रपूर्वक छद् धातोः यदा पूर्वं तत्र विशेषतया दन्तशब्दस्य स्थाने प्र इति योजयति एतद् उदाहरणं भवति एतदेव दन्त एतत् सर्वं प्रक्रिया समानं दन्त इत्यस्य स्थाने प्र करोति दन्तच्छदः इति भवति एकक्षणम् दन्तच्छदः इति तदनन्तरं पुनः प्रच्छदः इति तदुत्तरं वयं पश्यामः तृतीयम् उदाहरणं तत्र दत्तमस्ति तावदेव प्रच्छदः इति तत्र अद्वीति किमर्थम् इति अस्ति अर्थात् तत्र यदि उपसर्गद्वयं पुरतः भवति छादः इत्यस्य तर्हि तत्र किं भवति तत्र तु अयं ह्रस्वः न भवति तद् दर्शयितुमेव यदा प्रत्युदाहरणाय समुपच्छादः इति अस्ति
ससुपच्छादः इति दृश्यते, परन्तु समुपच्छादः इति अस्ति नमुद्रणदोषः। समुपच्छादः इत्यत्र उपसर्गद्वयमस्ति, सम अस्ति उप अस्ति, तर्हि तत्र उपसर्गद्वयं, तस्मात् तत्र छादः इत्यस्य आकारस्य ह्रस्वः न भवति। सूत्रे अद्युपसर्गस्य इति पदस्य तत्र दलप्रयोजनम् उक्तं, तेन तत्र यदा द्यु उपसर्ग रहितस्य अर्थात तत्र उपसर्गद्वयं यत्र भवति तत्र अयं ह्रस्वः न भवति। यदा दन्तच्छतः अथवा प्रच्छतः इत्यत्र एकः उपसर्गः अस्ति तत्र ह्रस्वः भवति, परन्तु समुपच्छादः इत्यत्र ह्रस्व उपसर्गद्वयमस्ति, सम अस्ति उप अस्ति, एतद्द्वयमस्ति इति कृत्वा तत्र किं न भवति, तत्र ह्रस्वः न भवति, उपधायाः ह्रस्वः न भवति। तत्र तद्दर्शयितुमेव अद्वीति किम् इति उक्तं सूत्रे, अद्युपसर्गस्य इति किमर्थम् इति तस्य प्रत्युदाहरणम् अस्ति। इतोपि अपरम् एकम् उदाहरणमपि दत्तमस्ति, आकरः। आकरः इति वयं जानीमः, तत्र यत्र खनि इति वदति खलु, आकरः इत्युक्ते मैन्, आकरः तत्र आकुर्वन्ति अस्मिन्, आकुर्वन्ति अस्मिन्, यदा यस्मात् जनाः अधिकं वस्तूनि प्राप्नुवन्ति खनिजं तादृशं स्थानं तत्र किं वदति, किं कथयति, आकरः इत्युच्यते। आकुर्वन्ति अस्मिन् इति आकरः इति, तत्र आकरः इति शब्दः रत्नाकरः इत्यादि शब्दाः प्रसिद्धाः भवन्ति, तत्र आकरः इति शब्दः, आकरः इति शब्दः तत्र तस्मात् आकरः इत्यस्मात् शब्दात् आकुर्वन्ति अस्मिन् इति आ उपसर्गपूर्वक कृ धातु, आ उपसर्गपूर्वक कृ धातु, अयं शब्दः अत्र छाद इति विषयः नास्ति, अत्र तु यदा पूर्वतनसूत्रस्य उदाहरणं पुंसि च संज्ञायाम् इति सूत्रस्य आ इति उपसर्गः कृ धातु, कृ धातु पुंसि संज्ञायां खप्रायेण इति सूत्रेण खप् प्रत्ययः, खप् प्रत्ययस्य खकारलोपे इतर अनुबन्धलोपे अ इति भवति, आकृ आ इति भवति। आर्धधातुकसंज्ञा, आर्धधातुकस्य आर्धधातुकसंज्ञा सार्वधातु आर्धधातुकयोः इति गुणः, तर्हि आ गुणः भवति चेत् किं भवति, कर् इति भवति, आ भवति, मिलित्वा आकर इति शब्दः व्युत्पद्यते, आकर इति। तस्मात् सुप्रत्ययः, सुप्रत्ययस्य विसर्गः आकरः इति रूपं भवति, आकरः इति रूपं। तत्तु एतस्य उदाहरणं नास्ति, तत्तु एतस्य सूत्रस्य उदाहरणं नास्ति, पूर्वसूत्रस्य उदाहरणम् इत्युक्ते पुंसि संज्ञायां खप्रायेण इति। अत्र तु छादेर्घे द्विपसर्गस्य इति सूत्रेण सह अस्य उदाहरणस्य कोऽपि सम्बन्धः नास्ति इति अस्माभिः ज्ञातम्। इदानीं वयम् अग्रे गच्छामः, अग्रिमं सूत्रं तत्र पश्यामः। इदं सूत्रं किं पश्यतु, गोचर गोचर संचर बहव्रज व्यजापन निगमाश्च। पश्यतु, अत्र द्विपदं सूत्रमस्ति, प्रथमं तु समस्तपदमस्ति। के शब्दाः तत्र सन्ति, गोचर, संचर, वह, व्रज, व्यज, आपण, निगम, एतेभ्यः शब्देभ्यः तत्र खप् प्रत्ययः भवति पुंसि। तत्र संज्ञायां तत्र किमस्ति, वस्तुतः खप् प्रत्ययः निपात्यन्ते, वस्तुतः खान्ताः निपात्यन्ते, अत्र खप् प्रत्ययविधानम् इति नास्ति, अत्र निपातनसूत्रमस्ति एतत्। अत्र एते शब्दाः गोचर संचर बहव्रज व्यजापन निगमाश्च। तत्र एतत् संज्ञायां करणाधिकरणयोः च पुंसी कृत् इति अस्ति,
वस्तुतः निपात्यन्ते पश्यतु गोचरादयः शब्दाः खप्रत्ययान्ताः निपात्यन्ते पूर्वस्मिन्नेव अर्थे इत्युक्ते करणाधिकरणयोः करणार्थे अधिकरणार्थे च इत्यर्थः करणार्थे अधिकरणार्थे च तत्र एते शब्दाः निपात्यन्ते तेन प्रक्रिया इति विषयः नास्ति अत्र एते शब्दाः निपात्यन्ते तत्र खान्ताः निपात्यन्ते इति सिद्धान्तकौमुदी पश्यतु खप्रत्ययान्ताः शब्दाः निपात्यन्ते तत्र प्रक्रिया इति नास्ति तत्र पूर्व अग्रे घन्यविधायकसूत्रमस्ति हलश्च इति एतत् सूत्रोत्तरं तत्र अग्रे एकं सूत्रं भवति हलश्च इति सूत्रमस्ति अग्रे यदा अत्र द्रष्टुं शक्नुमः पश्यन्तु हलश्च इति सूत्रमस्ति एतेन सूत्रेण खन्यप्रत्ययः विधीयते अनेन सूत्रेण खन्यप्रत्ययः विधीयते यदा अत्र पश्यतु खन्यस्यात् इति अस्ति खन्यप्रत्ययः विधीयते तस्य अपवादः अस्ति इदं सूत्रं तदेव अत्र उक्तं हलश्च इति वक्ष्यमाणस्य खन्योः अपवादः इति अत्र उक्तम् खन्योः अपवादः इति उक्तम् तस्मात् एते शब्दाः अत्र तत्र किं वदामः एते शब्दाः निपातिताः सन्ति एते निपातिताः शब्दाः एकैकशब्दं पश्यामः वयं निपातितशब्दाः सन्ति इति तत्र प्रथममस्ति तत्र गोचरः इति प्रथमः गोचरः इत्युक्ते तस्य अर्थः कः गावः चरन्ति अस्मिन् इति गोचरः देशः यत्र गावः चरन्ति तादृशः देशः गावः चरन्ति अस्मिन् इति गोचरः देशः इति अस्ति तत्र एवमस्ति चर गतिभक्षणयोः इति धातोः अयं शब्दः निष्पन्नः चर गतिभक्षणयोः इति धातुः गो गावः चरन्ति गोजस् गोचर खन्य भवितुम् अर्हति तत्र खन्य प्रत्ययस्य बाधा भवति अनेन सूत्रेण हलश्च इति सूत्रेण खन्य प्रत्ययः अग्रे भवितुम् अर्हति परन्तु अनेन सूत्रेण बाधितमस्ति एवं गोचर इति शब्दः निपात्यते गोचर इति भवति गोचर घ प्रत्ययः गोचर द्वितीयम् उदाहरणमस्ति संचरन्ति अनेन इति संचरः इत्युक्ते मार्गः संचरन्ति अनेन इति करणार्थे पूर्व उदाहरणमस्ति अधिकरणार्थे गावः चरन्ति अस्मिन् इति अधिकरणार्थे द्वितीयम् उदाहरणमस्ति संचरन्ति अनेन इति संचरः मार्गः संचरः मार्गः संचरः इत्युक्ते मार्गः इत्यर्थः तत्र करणार्थे अस्ति अनेन संचरन्ति इति अत्रापि एवमेव अस्ति सम उपसर्गपूर्वक चरु धातु सम उपसर्गपूर्वक चरु धातु चरु गतिभक्षणयोः तर्हि अत्रापि खञ्ज प्रत्ययः भवितुम् अर्हति अनेन सूत्रेण गोचर संचर वह व्रज व्यचापन निगमाश्च इति सूत्रेण अत्रापि किं भवति निपात्यते संचरः इति शब्दः कप्रत्ययान्तः निपात्यते वहः इति शब्दः स्कन्धः इत्यर्थः वहः इत्युक्ते स्कन्धः इत्यर्थः वहः स्कन्धः तस्मिन् अर्थे वहन्ति अनेन इत्यर्थे वहन्ति अनेन इत्यर्थे वहः स्कन्धः वहन्ति अनेन इति वहः स्कन्धः तत्र वह धातोः तत्रापि एवमेव वह प्रापणे इति धातु वह प्रापणे इति धातोः हलन्त धातु अस्ति तत्र खञ् प्रत्ययः भवितुम् अर्हति तं बाधित्वा अनेन सूत्रेण वहः इति शब्दः
तत्र निपात्यते। व्रजः व्रजन्ति तेन इति, व्रजन्ति तेन इत्यर्थे व्रजः व्रजः इति शब्दः। व्रजः इति वयं जानीमः, प्रसिद्धशब्दः व्रजः इति। यदा व्रजः इति व्रजन्ति व्रजति व्रजन्ति तेन इति व्रजः, तदपि निष्पाद्यते। व्रज धातु व्रजगतौ इति धातु, व्रजगतौ इति धातोः अयं शब्दः निष्पद्यते। व्यजः तालवृन्तम् इति अग्रिममस्ति। तालवृन्तं तत्र व्यजः व्यजन्ति तेन इति। यदा वयं जानीमः, यदा राजदरबार इत्यादिषु तत्र व्यजः भवति, तालवृन्दं भवति, तत्र वीजनं कुर्वन्ति तेन, तदस्ति व्यजः। व्यजः तालवृन्तम् इति अस्ति। व्यजः इति तालवृन्तम् इति। वि उपसर्गपूर्वक अज् धातु, वि उपसर्गपूर्वक अज् धातोः व्यजः इति शब्दः निष्पद्यते। तत्र किं नास्ति, निपातनमस्ति। अन्यथा तत्र अज् धातु अस्ति चेत् वि भावः गतदिने वयं दृष्टवन्तः। अजेः वि स्यात् द्यौ इति वायौ इति सूत्रं वयं ह्यः दृष्टवन्तः। अज धातोः वि भावः भवति इति वयं ह्यः दृष्टवन्तः। तदत्र न भवति। किमर्थम्? अत्र निपातनमस्ति। निपातनमस्ति इति कृत्वा अच धातोः वि भावः न इति एतद् वाक्यम्। एतस्य आशयः इदं सूत्रम् अत्र न प्रवर्तते इति अस्ति। एतत् सूत्रम् अत्र न प्रवर्तते। यदा वयं ह्यः दृष्टवन्तः अजेः वि स्यात् यौ इति वयं दृष्टवन्तः, तदत्र न प्रवर्तते। तद् अभूत्। विभावः अन्य एतेन सूत्रेण न भवति। अत्र य अस्ति, तत्र इतोपि एकं सूत्रमस्ति। अस्तु, तत्र किं सूत्रमस्ति? अजेर्व्यकजपोः, रैट्, अजेर्व्यकजपोः इति सूत्रेण तद् भवितुमर्हति। तद् अत्र न प्रवर्तते इति तस्य आशयः। एकक्षणम्। अस्तु, तर्हि तदभवत्। पुनः किमस्ति? आपणः पण्यस्थानम्, इदम् अग्रिमम् आपणः पण्यस्थानम् इति अस्ति। आपणः पण् धातु, एत्य तस्मिन् आपण्यते इति आपणः। एत्य तस्मिन् आपण्यते, यत्र सर्वे जनाः आगत्य व्यवसायं कुर्वन्ति इत्यर्थे आपणः, मार्केट्। आपणः इति मार्केट् इत्यर्थः। किमर्थं तस्य एत्य तस्मिन् आपण्यते इति? पण् व्यवहारः, पण् व्यवहारे स्तुतौ च इति धातु। पण् धातु पण् व्यवहारे स्तुतौ च इति धातोः आ उपसर्गपूर्वक धातोः आपणः इति शब्दः निष्पद्यते। निगच्छन्ति अनेन इति निगमः छन्दः। अर्थात् तत्र एवमस्ति, वेदः, निगम इति शब्दस्य वेदः इत्यर्थः। केन कारणेन? निगच्छन्ति अनेन, अर्थात् जनाः एतेन धर्माधर्मयोः निर्णयं कुर्वन्ति इति निगमः। निगमशब्दस्य व्युत्पत्ति एवं भवति, निगच्छन्ति अनेन इति निगमः। निगच्छन्ति अनेन इत्यस्य कः अर्थः? येन लोकः धर्माधर्मयोः निर्णयं करोति तादृशं शास्त्रं वेदः इत्यर्थः। छन्दः इति वेदः इत्यर्थः। नि उपसर्गपूर्वक गम धातोः निगमः इति शब्दः भवति। नि उपसर्गपूर्वक गम धातोः निगमः इति। निगमः इति शब्दः।
अन्तिमं तत्र चात् कषः च इति अस्ति सूत्रे चकारग्रहणम् अस्ति पश्यतु चकारग्रहणेन अत्र उक्तविषयान् विहाय अन्यत्रापि एवं भवति इति तस्य आशयः निकषः इति शब्दः निकषः इति शब्दः अत्र दत्तः नास्ति परन्तु चकारग्रहणेन किं ज्ञातव्यं गोचरसञ्चरवहव्यच वहव्रजव्यचापणनिगमाश्च इत्यत्र चकारपठनेन अनुक्तशब्दानामपि भवति कुत्रचित् सूत्रे अनुक्तशब्दानामपि भवति तदेव चात्कषः इति नि उपसर्गपूर्वक कषु धातोः निकषः इति शब्दः निकषः इति भवन्तः जानन्ति निकषः निकषः इति यत् शार्प् कर्तुम् उपयुज्यते गद्यं कवीनां निकषं वदन्ति इति प्रसिद्धं वाक्यं निकषः इति शब्दः एवम् एतावत्पर्यन्तं तस्य शब्द सूत्रस्य विवरणमस्ति निगच्छन् एतावत् इदानीम् इदं सूत्रमत्र एतस्य सूत्रस्य विवरणम् अत्र समाप्तं गोचर सञ्चर वह व्रज व्यज आपण निगमाश्च इति तत्र सूत्रमस्ति तत् समाप्य वयम् अग्रे गच्छामः अग्रिमं सूत्रमस्ति अवेः तृस्नोर्घन् इति सूत्रमस्ति तृच स्त्रुच तृच स्त्रुच तृस्त्रौ तृच स्त्रुच तृस्त्रौ तयोः इति तृस्त्रोः खञ्जप्रत्यय विधायकं सूत्रम् अव उपसर्गपूर्वक तृ धातु अव उपसर्गपूर्वक स्त्रू धातु एताभ्यां करणार्थे अधिकरणार्थे च तत्र प्रायेण खञ् प्रत्ययः भवति इत्यर्थः खञ् प्रत्ययः भवति अव उपसर्गपूर्वक तृ एतत् पश्यतु अव उपसर्गपूर्वक तृ अवेः तृ अवेः इति सप्तमी एकवचनं तृस्त्रोः इति षष्ठी द्विवचनं खञ् इति प्रथमा एकवचनं तर्हि अवे उपपदे तरतेः स्त्रीणादेश्च धातोः करणाधिकरणयोः संज्ञायां खञ् प्रत्ययः भवति इति सूत्रार्थः अवे उपपदे तरतेः स्त्रीणादेश्च धातोः करणाधिकरणयोः इति तत्रार्थे संज्ञायां खञ् प्रत्ययः भवति तत्र एवं खञ् प्रत्ययः खस्य अपवादः यथा खप् प्रत्ययस्य पुंसि संज्ञायां खप्रायेण इत्यस्य अपवादः एषः खञ् प्रत्ययः इति अपवादः करणाधिकरणयोः इति अनुवर्तते च इति अनुवर्तते पुंसि इति अनुवर्तते कृत् इति अनुवर्तते एवम् अव उपसर्गपूर्वक स्त्रू अव उपसर्गपूर्वक स्त्रू इति उदाहरणद्वयमस्ति अवतारः इति तृ धातु प्लवनसन्तरणयोः इति अस्ति प्लवनसन्तरणयोः इति प्लवनसन्तरणयोः इत्यर्थे पश्यतु तृ धातु अस्ति तृ धातु प्लवनसन्तरणयोः इति अर्थे अयं धातुः तरति इति वयं जानीमः एतत् धातु नवीनधातुः नास्ति तर्हि तत्र अव इति उपसर्गः अनन्तरं तस्मात् तृ धातु तस्मात् खञ् प्रत्ययः भवति चेदपि अ इत्येव अवशिष्यते ञकारस्य लोपः भवति खकारस्यापि रसकोत्तद्धिते लोपः भवति अव तृ अ इति भवति अव तृ अनेन सूत्रेण अव तृ अ इति स्थिते अचोञिणिति इति सूत्रेण अत्र वृद्धिः भवति तर्हि अव ता इति भवति अव ता ऋ आ इति भवति पश्यतु इदानीं प्रातिपदिकम् अभवत् अव ता
र इति प्रातिपदिकं भवति। तस्मात् सुप्रत्ययः सुप्रत्ययस्य रूपे विसर्गे अवतारः इति रूपं भवति। कूपादिः कूपादेः अवतारः इति उक्तम्। अवतरति अनेन इति अवतारः शब्दः प्रसिद्धः। अवतरति अनेन इति यदा यत्र येन द्वारा स्नानादिकं कर्तुम् अधः गच्छति तत्र अवतारः इति भवति। घाट् नदी इत्यादि इत्यादि तत्र तस्य यस्य सोपानानि भवन्ति तद् अवतारः इति उच्यते। यदा नदी घाट् तादृशस्थानेषु यदा भवन्तः तत्र अवतरणार्थं यानि सोपानानि भवन्ति तानि एतद् भवति एवं भवति। तत्र एतत् तस्य उदाहरणं। स्त्र इति अस्ति। स्त्र इति अवस्थीर्यन्ते अनेन इति अवस्थारः। अवस्थारः इत्युक्ते जवनिका। अवस्थारः इत्युक्ते जवनिका इत्यर्थः। अवस्थारः एवमेव समानं। स्त्र इति स्त्रन्य आच्छादने इति धातोः अयम् इदं रूपं भवति। स्त्रन्य आच्छादने स्त्रन्य आच्छादने इति अस्ति। स्त्रन्य आच्छादने इति धातोः तत्र अयं शब्दः भवति। तावदेव तत्र तस्य। इदम् अग्रिमं सूत्रमस्ति हलश्च। हलश्च इति अग्रिमं सूत्रम्। एतत् प्रसिद्धमस्ति। हलश्च इति हलः च इत्युक्ते कर्णाधिकरणयोः च पुंसि खञ् इति अनुवर्तते। अनन्तरं खञ् इति तत्र अनुवर्तते। अवेस्त्रौ खञ् इति सूत्रात् हलन्तधातुभ्यः हलन्तेभ्यः धातुभ्यः खञ् प्रत्ययः भवति। एतद् बहु प्रसिद्धमस्ति। हलन्तधातुभ्यः यदा हलन्तधातुभ्यः ख अपवादः एतदस्ति। हलन्तात् खञ् स्यात् इति उक्तम्। काशिकायाम् अस्ति। हलन्तात् धातोः कर्णाधिकरणयोः खञ् प्रत्ययः भवति इति उक्तम्। हलन्तात् धातोः कर्णाधिकरणयोः खञ् प्रत्ययः भवति इति अर्थः। तत्र उदाहरणाय एवं द्वित्रि उदाहरणानि दत्तानि। हलन्तात् खञ् स्यात् इति उक्तम्। अत्रापि ख अपवादः इत्युक्तं। तदनन्तरं तत्र उदाहरणमस्ति। यदा रामः इति प्रसिद्धम् उदाहरणं। तत्र रमन्ते योगिनः अस्मिन् इति रामः इति रम धातु। रम धातोः यदा एवमस्ति रम धातु तस्य रामः इति शब्दस्य कः अर्थः? रमन्ते योगिनः अस्मिन् इति। योगिजनः यत्र रमणं करोति आनन्दिताः भवन्ति इत्यर्थे राम इति शब्दः रम धातु। तत्र मूलधातुः अस्ति रम धातुः अस्ति। रम धातु रमु क्रीडायाम् इति धातुः अस्ति। रमते रमु क्रीडायाम् इति धातोः रम धातोः खञ् प्रत्ययः वृद्धि भवति। रम अत उपधायाः इति उपधा वृद्धि। तर्हि तत्र राम इति भवति। राम राम इति भवति। तस्मात् सुप्रत्ययस्य ऋत्वे विसर्गे रामः इति रूपं भवति। एवमेवम् अपपूर्वक मृजु धातु। अप इति पूर्वं भवति। अपपूर्व मृज धातु भवति। मृज धातु। मृज धातोः एवं तत्र किं भवति? खञ् प्रत्ययः भवति। खञ् प्रत्ययः। तर्हि अप वृद्धि भवति चेत् मार्ज इति भवति। आ भवति। मार्ज आ। अपमार्ज आ इति भवति। अपमार्ज आ इति तिष्ठति। तत्र मृजेर्वृद्धिः इति सूत्रमस्ति। मृजेर्वृद्धिः इति सूत्रेण
तत्र अप मार्च अ चचोः कुखिण्यतोः इति चकारस्य कुत्वं भवति चेत् आ पा मार्ग इति भवति अपामार्ग अपमार्ग इति भवति तत्र एकवृत्तिः भवति वदामि अपमार्ग इति भवति चचोः कुखिण्यतोः एतत् सूत्रं पूर्वम् अस्माभिः पठितमस्ति चचोः कुखिण्यतोः इति कुत्वं भवति जकारस्य स्थाने गकारः भवति मिलित्वा अपमार्ग इति भवति उपसर्गस्य खन्यमनुष्ये बहुलं पूर्वम् अस्माभिः चर्चा कृता सूत्रमस्ति किमस्ति उपसर्गस्य खनि अमनुष्ये बहुलम् इति सूत्रेण तत्र उपसर्गस्य दीर्घः भवति चेत् किं भवति अपा इति भवति मार्ग तस्मात् सुप्रत्ययः पुनः वृत्ते विसर्गे अपामार्गः इति भवति एवम् अपामार्गः अपमृज्यते अनेन इति व्याध्यादिः इति अर्थात् अपामार्गः इत्युक्ते औषधम् इत्यर्थः औषधविशेषः एवमेव विमार्गः इति विमार्गः इत्युक्ते वृक्षविशेषः अस्ति समूहनी वृक्षविशेषः इति अस्ति विमार्गः इति अस्ति विमार्गः इति तत्र कौमुदीकारः तत्र दीर्घं न करोति विमार्गः इति काशिकाकारः विमार्गः इति उच्यते इति भेदः अस्ति तावत् अत्र विमार्गः इत्यस्ति काशिकायां विमार्गः इति अस्ति पश्यतु अत्र विमार्गः इति अस्ति तत्र दीर्घः कृतः अस्ति उपसर्गस्य सिद्धान्तकौमुद्यां तु अत्र पश्यतु विमार्गः इति अस्ति तस्मात् रूपद्वयं तत्र दृश्यते विमार्गः इत्यपि दृश्यते विमार्गः इत्यपि दृश्यते एतेन सह इदं सूत्रम् अत्र समाप्तं शान्तिमन्त्रेण अलं कुर्मः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् शान्ति मिलामः धन्यवादः महोदय। धन्यवादः